स्तोत्र नंबर 2 श्री धर्मनंदनाष्टकम्। मुक्तानां सदसि सदा विराजमानं पूर्णेन्दु प्रवरमुखाब्जपत्रनेत्रं मन्दार स्थलरुहकुन्दसारहारं धर्माङ्ग प्रभवमहं हरिं प्रपद्ये। अम्भोज ध्वजकलशाङ्कुशोर्ध्वरेखा गोपाद प्रमुखसुलक्ष्मपादपद्मं सामोद भ्रमरविगुञ्जितावचूलं धर्माङ्ग प्रभवमहं हरिं प्रपद्ये। भक्तेभ्यो विहितसबीजसाङ्ख्ययोगं प्रावार प्रचलितकञ्चुकाभिरामं श्रीखण्ड प्रवरतमालपत्रमीशं धर्माङ्ग प्रभवमहं हरिं प्रपद्ये। विद्योतन् मणिमय हेमकुण्डलश्री कर्णाग्रोत्तमकुसुमावतंसरम्यं श्रीवत्सोल्लसितभुजान्तरं सदीशं धर्माङ्ग प्रभवमहं हरिं प्रपद्ये। संसार प्रशमनकारणप्रतापं बिभ्राणं सुरुचिरमौक्तिकीं च मालां हस्ताग्रे सुललितमालिकां दधानं धर्माङ्ग प्रभवमहं हरिं प्रपद्ये। शान्तानां विदलितमानमत्सराणां कामादि प्रबलविपक्षनिर्जयानां साधूनाम् अनिशमवेक्षणीयरूपं धर्माङ्ग प्रभवमहं हरिं प्रपद्ये। वेदान्तैरुदितसुकीर्तिमाप्तकामं जुष्टाङ्घ्रिं विजितविदूषणैर्मुनीन्द्रैः ब्रह्माण्ड स्थपतिसुरेश्वरैकनाथं धर्माङ्ग प्रभवमहं हरिं प्रपद्ये। रम्याणां विमलसुवर्णभूषणानां श्रीमत्ताम् अवयवशोभया दधानं घर्मान्त प्रभवनवीनमेघनीलं धर्माङ्ग प्रभवमहं हरिं प्रपद्ये।